भाषा शिक्षण में आप सभी का हार्दिक स्वागत है। पिछले पाठ में हमने भूत, कृदंत, तवतु, प्रत्यय आदि के रूपों का अध्ययन किया। इस पाठ में हम फिर से पिछले पाठ की अभ्यास करेंगे और साथ में अव्यय रूपों के बारे में भी जानेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे वयं तवतु प्रत्ययान्तानां परिचयं प्राप्तवन्तः। अस्मिन् पाठे वयं तद्विषये अभ्यासं कुर्मः। अहम् एकं वाक्यं लिखामि। बालकः विद्यालयं गतवान्। एकवचने अस्ति। बालकाः विद्यालयं गतवन्तः। एकवचनतः बहुवचनं प्रति परिवर्तनं कृतमस्ति। इदानीम् एकवचनतः बहुवचनं प्रति परिवर्तनं कुर्वन्ति वा? यथा बालकः विद्यालयं गतवान्, बालकाः विद्यालयं गतवन्तः। वदन्ति अहम् एकवचनं वदामि, भवन्तः बहुवचनं वदन्तु। बालकः विद्यालयं गतवान्, युवकः योगाभ्यासं कृतवान्, नर्तकः नृत्यं कृतवान्, अलसः निद्रां कृतवान्, सैनिकः जयं प्राप्तवान्, बालकः ग्रन्थं स्मृतवान्। उत्तमम्। एवमेव बालिका पाठं पठितवती, बालिकाः पाठं पठितवत्यः। बालिका विद्यालयं गतवती, बालिकाः विद्यालयं गतवत्यः। स्त्रीलिङ्गे एवं रूपं भवति। वयम् अभ्यासं कुर्मः। बालिका पाठं पठितवती, वैद्या चिकित्सालयं गतवती, सखी नगरं गतवती, भगिनी गानं गीतवती, लेखिका लेखं लिखितवती, नटी नृत्यं कृतवती। अब आप जान गए होंगे कि पुल्लिंग में एक वचन और बहुवचन में वान, वन्तः ऐसे रूप होंगे। स्त्रीलिंग में तो वती, वत्यः ऐसे रूप होंगे। अहम रामायणं महाभारतं भगवद्गीताञ्च पठामि। अहम अन्नं पायसं
लड्डुकं च खादामि। सुब्रह्मण्य, लेखनीं करवस्त्रं च आनयतु। मया स्वीकरोतु आर्य। धन्यवादः। गच्छतु। अभिषेक आगच्छतु। भवान् करवस्त्रं लेखनीं महाभारतं च नयतु। धन्यवादः। स्वागतम्। मम गृहे माता पिता भ्राता च सन्ति। भवतः गृहे के सन्ति? मम गृहे माता पिता अग्रजः अग्रजा पितामहः च सन्ति। बहु उत्तमम्। भवत्याः गृहे के सन्ति? मम गृहे माता पिता मातामही च सन्ति। उत्तमम्। भवत्याः गृहे के सन्ति भोः? मम गृहे माता पिता पितामही अनुजा च सन्ति। बहु उत्तमम्। भवन्तः किं किं खादन्ति वदन्तु। अहं कदलीफलम् आम्रफलं मोदकं च खादामि। अहं लड्डुकं पायसं च खादामि। उत्तमम्। भवन्तः कां भाषां जानन्ति वदन्ति वा? अहं संस्कृतभाषां कन्नडभाषां हिन्दीभाषां आङ्ग्लभाषां च जानामि। बहु समीचीनम्। अहं संस्कृतभाषां कन्नडभाषां हिन्दीभाषाम् आङ्ग्लभाषां च जानामि। बहु समीचीनम्। भवन्तः किं किं कुर्वन्ति इति वदन्ति वा? अहं श्रवणं क्रीडनम् अध्ययनं च करोमि। उत्तमम्। भवती किं किं करोति? अहं पठनं योगाभ्यासं नृत्यं च करोमि। बहु समीचीनम्। इदानीं भवन्तः च योजयित्वा वाक्यानि वदन्ति वा? भवान् वदतु। अहं भोजनं चायं जलं च इच्छामि। भवान् वदतु। अहं पद्यं गद्यं नाटकं च लिखामि। बहु उत्तमम्। भवती वदतु। अहं देवालयं ग्रन्थालयं चिकित्सालयं च गच्छामि। भवती वदतु। अहं देवं गुरुं मातरं पितरं च नमामि। बहु समीचीनम्। अहं दिल्लीनगरं चेन्नैनगरं उज्जयिनीनगरं च दृष्टवान्। भवन्तः किं किं दृष्टवन्तः? भवान् वदतु। अहं हुबळीनगरं धारवाडनगरं कल्कत्तानगरं च दृष्टवान्। उत्तमम्। अहं कल्कत्तानगरं चेन्नैनगरं मुम्बैनगरं च दृष्टवती। उत्तमम्। च समुच्चयार्थक अव्यय है। समान विभक्ति वाले शब्दों के बाद इसका प्रयोग किया जाता है। अभिषेकः कोलाहलं करोति, अतः अहं ताडयामि। मम बहु पिपासा अस्ति, अतः अहं जलं पिबामि। बहु बुभुक्षा अस्ति, अतः भोजनं करोमि। वाहने इंधनं नास्ति, अतः वाहनं न चलति। अतः अतः उपयोगं कृत्वा वाक्यानि वदन्ति वा? भवान् वदतु। अहं विज्ञानी, अतः अहं संशोधनं करोमि। उत्तमम्। भवती वदतु। अहं परिश्रमं करोमि, अतः परीक्षायाम् उत्तम अंकान् प्राप्नोमि। बहु समीचीनम्। मह्यम् आसक्तिः अस्ति, अतः अहं ज्ञानं सम्पादयामि। एतद्विषये वयम् अन्यम् अभ्यासं कुर्मः। यथा गोपालः रुग्णः अस्ति। अतः
भवन्तः अग्रे पूरयन्ति यथा गोपालः रुग्णः अस्ति अतः सः शालां न गच्छति। भवन्तः वदन्ति वा? भवान् वदतु। गोपालः रुग्णः अस्ति अतः सः निद्रां करोति। उत्तमम्, उपविशतु। अन्यः कः वदति? सुब्रह्मण्य वदतु। गोपालः रुग्णः अस्ति अतः सः बहिः किमपि न खादति। ओहो, भवती वदतु। गोपालः रुग्णः अस्ति अतः सः वैद्यालयं गच्छति। उत्तमं, भवती वदतु। गोपालः रुग्णः अस्ति अतः सः गीतं न गायति। ओहो, लावण्य वदतु। गोपालः रुग्णः अस्ति अतः सः न क्रीडति। बहु समीचीनम्। एवमेव मन्त्री आगच्छति अतः कार्यक्रमः भवति। मन्त्री आगच्छति अतः जनसम्मर्दः भवति। भवन्तः वदन्ति वा? उत्तमं, भवान् वदतु। मन्त्री आगच्छति अतः आरक्षकाः सिद्धाः भवन्ति। अन्या का वदति? भवती वदति वा? वदतु। मन्त्रिः आगच्छति अतः सर्वे तं नमन्ति। मन्त्रिः न, मन्त्री वदति वा? मन्त्री आगच्छति अतः सर्वे तं नमन्ति। उत्तमं, भवती वदतु। मन्त्री आगच्छति अतः सभाङ्गणे सर्वे उत्तिष्ठन्ति। उत्तमं। परीक्षा अस्ति अतः छात्राः निद्रां न कुर्वन्ति। एवं भवन्तः एकैकवाक्यं वदन्ति? वदन्तु। परीक्षा अस्ति अतः सर्वे छात्राः शालाम् आगच्छन्ति। उत्तमं। परीक्षाः न, परीक्षा अस्ति अतः वदतु। भवतः वाक्यं वदतु। परीक्षा अस्ति अतः सर्वे छात्राः शालाम् आगच्छन्ति। परीक्षा अस्ति अतः सर्वे छात्राः दैवभक्ताः भवन्ति। अत्र वदतु। परीक्षा अस्ति अतः वयम् अधिकं पठामः। उत्तमं। परीक्षा अस्ति अतः अहं परिश्रमेण पठामि। उत्तमं। परीक्षा अस्ति अतः वयं सर्वे सम्यक् पठामः। ओ, बहु उत्तमम्। एवमेव उत्सवः अस्ति अतः अहं सम्यक् मधुरं खादामि। वाक्यानि वदन्ति वा? कः वदति? अहं वदामि। उत्तिष्ठतु। उत्सवः अस्ति अतः सर्वे जनाः उत्सुकाः भवन्ति। उत्तमम्। अहं वदामि। उत्सवः भवति तदा सर्वे जनाः देवालयं गच्छन्ति। उत्तमम्। उत्सवः अस्ति अतः सर्वे नववस्त्रं धरन्ति। उत्सवः अस्ति अतः माता मोदकान् पचति। उत्तमम्। उत्सवः अस्ति अतः मम गृहे सर्वे जनाः पूजां कुर्वन्ति। बहु समीचीनम्। उत्सवः अस्ति अतः अहं देवं पूजयामि। बहु उत्तमम्। इसलिए इस अर्थ में अतः अव्यय का प्रयोग किया जाता है। मम हस्ते नाणकम् अस्ति। नाणकं वामहस्ते अस्ति वा दक्षिणहस्ते अस्ति वा? वदन्तु। नाणकं वामहस्ते एव अस्ति। अहं संस्कृतेन एव संभाषणं करोमि। अहं देशसेवाम् एव करोमि। अहं चायम् एव पिबामि। मम पिता कार्यालये एव अस्ति। एवम् एव उपयोगं कृत्वा वाक्यं वदन्ति? कः वदति? वदतु। अहं सत्यमेव वदामि। बहु उत्तमम्। अहं मातुः आज्ञाम् एव पालयामि। समीचीनम्।
कः वदति? हाँ वदतु। अहं युद्धकाले एव शस्त्राभ्यासं करोमि। हाँ वदतु। अहं गृहे एव जलं पिबामि। एवम्? अहं गृहे एव गायामि। शालायामेव अस्मि। अहं परीक्षाकाले एव अभ्यासं करोमि। बहु उत्तमा भवति, समीचीनं। वयम् इदानीम् अन्यम् अभ्यासं कुर्मः। यथा अहम् एकं वाक्यं लिखामि। अहं प्रातः रोटिकां खादामि। एव अत्र एव योजयित्वा वाक्यं वदन्ति वा? यथा अहं प्रातः एव रोटिकां खादामि। सायंकाले खादन्ति वा? मध्याह्ने खादन्ति वा? कदा खादन्ति? उत्तमम्। एवमेव अन्यत्र योजयन्ति वा? योजयतु। अहं प्रातः रोटिकाम् एव खादामि। उत्तमम्। हाँ अहमेव प्रातः रोटिकां खादामि। उत्तमम्। अहं प्रातः रोटिकां खादामि एव। उत्तमम्। अब आप जान गए होंगे कि निश्चयार्थ में एव शब्द का प्रयोग किया जाता है। इस विषय में हम एक दृश्य देखेंगे और देखेंगे कि कैसे एव शब्द का प्रयोग किया जाता है। मालती, आम्, मम उपनेत्रं कुत्र अस्ति? तत्र एव अस्ति। अत्र कुत्रापि नास्ति एव खलु? तत्र एव अस्ति भोः, सम्यक् पश्यतु। अत्र नास्ति एव। अहं जानामि भोः, तत्र एव अस्ति। अत्र नास्ति एव भोः। अहो पश्यतु, अत्र एव अस्ति। ओहो, अत्र एव अस्ति किल? अस्तु, आगच्छामि। भवतु। सुब्रह्मण्य, एकं वाक्यं वदतु। अहं प्रतिदिनं शालां गच्छामि। अहं न श्रुतवान्। सः किम् इति उक्तवान्? सः अहं प्रतिदिनं शालां गच्छामि इति। सः प्रतिदिनं शालां गच्छामि इति उक्तवान्। उत्तमम्। भवती एकं वाक्यं वदतु। रमा प्रतिदिनं देवालयं गच्छति। अहं न श्रुतवान् भोः। सा किम् इति उक्तवती? सा रमा प्रतिदिनं देवालयं गच्छति इति उक्तवती। उत्तमम्। वयम् इदानीम् एकम् अभ्यासं कुर्मः। अहम् एकं शब्दं लिखामि। अहं किम् इति लिखितवान्? भवान् परीक्षा इति लिखितवान्। उत्तमम्। अहं किम् इति लिखितवान्? भवान् महाराजः इति लिखितवान्। उत्तमम्। सः कर्णे किं वदति? एषः अहं शालां गच्छामि इति उक्तवान्। उत्तमम्।
सा किम इति वदति? सा रामं पाठं पठति इति वदति। उत्तमम्। विनय, सः कर्णे किम इति उक्तवान्? एषः श्वः शाला अस्ति वा इति पृष्टवान्। ओहो, श्वः शाला अस्ति वा इति पृष्टवान् वा? अस्तु। सा कर्णे किम उक्तवती? सा मम वस्त्रं नूतनं वा इति पृष्टवती। वस्त्रं नूतनं वा इति पृष्टवती वा? अस्तु, उपविशतु। साधयतु अथवा विनश्यतु इति महात्मा गांधीजी उक्तवान्। कः किम इति उक्तवान्? साधयतु अथवा विनश्यतु इति महात्मा गान्धी उक्तवान्। इदानीम् एकम् अभ्यासं कुर्मः। अहं पत्राणि प्रदर्शयामि। भवन्तः पत्रं दृष्ट्वा कः किं वदति इति वदन्ति वा? आम्, वदामः। शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः उक्तवान्। पुनः वदन्तु। शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः उक्तवान्। जय जवान जय किसान इति लाल बहादुर शास्त्री उक्तवान्। सहसा विदधीत न क्रियाम् इति भारविधिः उक्तवान्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे इति श्रीकृष्णः उक्तवान्। बहु उत्तमम्। गृहे माता अस्ति। माता सम्यक् पठतु इति वदति। भवतां गृहे माता किं किम् इति उक्तवती? वदन्ति वा? माता अधिकं दूरदर्शनं न पश्यतु इति उक्तवती। मम माता, पुनः वदतु। मम माता अधिकं दूरदर्शनं न पश्यतु इति उक्तवती। उत्तमम्। गृहकार्यं करोतु इति माता उक्तवती। समीचीनं। गृहे अन्ये के किं वदन्ति इति वदन्तु। मम पिता सत्यं वद इति उक्तवान्। अद्य मम पिता शुभं भूयात् इति उक्तवान्। इति शब्द का अर्थ अब आप समझ गए होंगे। वयम् इदानीम् एकं सुभाषितं शृणुमः। आयत्यां गुणदोषज्ञः तदा त्वे क्षिप्रनिश्चयः अतीते कालशेषज्ञो विपदा नाभिभूयते। आयत्यां गुणदोषज्ञः तदा त्वे क्षिप्रनिश्चयः अतीते कार्यशेषज्ञो विपदा नाभिभूयते। तस्य अर्थः एवम् अस्ति। कश्चन उत्तम कार्यकर्ता कथं व्यवहारं करोति, भविष्यत्काले यद् कार्यं करणीयं कार्यस्य गुणाः के अवगुणाः के इति सः चिन्तयति। तदा त्वे क्षिप्रनिश्चयः। यदा कार्यं सन्निहितं भवति तदा अनुक्षणं निर्णयं करोति।
अतीते कार्यशेषज्ञः यद् कार्यं शिष्टं भवति तस्य किम् इति चिन्तयति। एवं यद् कार्यम् अतीतमस्ति तत्र किं शिष्टम् इति चिन्तयति। विपदा नाभिभूयते। जिस व्यक्ति को भले बुरे कार्यों के परिणाम के बारे में ज्ञान होता है और वह साथ में तत्काल ही निर्णय भी ले सकता है और वह यह भी जानता है कि कौन सा काम अभी करना बाकी है, उसके जीवन में, ऐसे व्यक्ति के जीवन में कभी भी किसी भी प्रकार की परेशानी नहीं आएगी। संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पिछले पाठ में हमने कई अव्ययों के बारे में जानकारी प्राप्त की। इस पाठ में भी 2-3 अव्यय और 2-3 क्रियापद के बारे में जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। पूर्वतन पाठे वयम् इति विषये अभ्यासं कृतवन्तः। भवन्तः ज्ञातवन्तः किल? वाक्यानि वक्तुं शक्नुवन्ति किल? का वदति? साधयतु अथवा विनश्यतु इति गान्धी महोदयः उक्तवान्। उत्तमम्। शरीरमाद्यं खलु धर्मसाधनम् इति कालिदासः उक्तवान्। उत्तमम्। स्वराज्यं जन्मसिद्ध अधिकारः इति तिलकः उक्तवान्। उत्तमम्। अन्यः कः वदति? एकाग्रतया पठतु इति मम माता सर्वदा उक्तवती। एतदेव वाक्यं वयं परिवर्तनं कृत्वा वक्तुं शक्नुमः। यथा एकाग्रतया पठतु इति माता उक्तवती। माता उक्तवती यत् एकाग्रतया पठतु। द्वारं पिदधातु इति शिक्षकः उक्तवान्। शिक्षकः उक्तवान् यत् द्वारं पिदधातु। संस्कृतं वदतु इति अहं वदामि। अहं वदामि यत् संस्कृतं पठतु। अहं वदामि यत् संस्कृतं वदन्तु। दीपं ज्वालयतु इति सेवकः वदति। सेवकः वदति यत् दीपं ज्वालयतु। उष्णं जलं पिबतु इति वैद्यः वदति। वैद्यः वदति यत् उष्णजलं पिबतु। यत् इति विषये ज्ञातवन्तः वा? इदानीम् एकम् अभ्यासं कुर्मः। अहम्
इति इति उपयोगं कृत्वा वाक्यं वदामि। भवन्तः परिवर्तनं कुर्वन्ति? उदाहरणार्थं सः अप्रयोजकः इति पिता चिन्तयति। पिता चिन्तयति यत् सः अप्रयोजकः। वदन्ति वा? कष्टम् अस्ति इति अधिकारी वदति। सत्यं वद इति गुरुः शिष्यं वदति। न शक्नोमि इति कृपया न वदतु। कृपया न वदतु यत् न शक्नोमि। गृहपाठम् आनयतु इति शिक्षिका वदति। धैर्यं सर्वत्र साधनम् इति ज्येष्ठाः वदन्ति। दानं करोतु इति माता उक्तवती। फलं खादतु इति वैद्यः उक्तवान्। अहं श्रान्ता इति लता उक्तवती। इदानीं भवन्तः इति इति परिवर्तनं कृत्वा एकैकं वाक्यं वदन्ति वा? वदतु। उपनिषत् वदति यत् सत्यं वद धर्मं चर। माता वदति यत् कोलाहलः मास्तु। उत्तमं। माता वदति यत् क्रियाशीलः भवतु। बहु उत्तमं। माता वदति यत् शुभं भूयात्। पितामही वदति यत् पादं प्रक्षालयतु। अब आप समझ गए होंगे कि हिंदी में जहाँ की शब्द का उपयोग किया जाता है वहाँ संस्कृत में यत् शब्द का उपयोग किया जाता है। पूर्वतन पाठे वयम् अपि इत्यस्य अभ्यासं कृतवन्तः। स्मरन्ति किल? अहम् एकम् उदाहरणं वदामि। अहं चलनचित्रं पश्यामि। अभिषेकः अपि चलनचित्रं पश्यति। युवकः दूरदर्शनं पश्यति। अहमपि दूरदर्शनं पश्यामि। शिक्षकः विद्यालयं गच्छति। अहमपि विद्यालयं गच्छामि। इदानीं वयम् एकम् अभ्यासं कुर्मः। अहम् एकं वाक्यं वदामि। भवन्तः अपि योजयित्वा वाक्यं वदन्ति वा? बालकः शालां गच्छति। भवन्तः अहमपि शालां गच्छामि इति वदन्ति। ज्ञातम्? बालकः शालां गच्छति। अहं चायं पिबामि। सः गीतं गायति। माता दूरदर्शनं पश्यति। रोगी चिकित्सालयं गच्छति। अहं देशसेवां करोमि। इसका अर्थ तो आप जान ही गए होंगे। मम नाम नागराजः। अहं शिक्षकः अस्मि। अहं
शिक्षकः अस्मि, अहं युवकः अस्मि, अहं युवकः अस्मि, अहं देशभक्तः अस्मि। इदानीं भवन्तः एकैकं वाक्यं वदन्ति वा? कः वदति? अहं दैवभक्तः अस्मि। उत्तमम्। अहं क्रीडापटुः अस्मि। उत्तमम्। अहं बुद्धिमान् अस्मि। अहं गायिका अस्मि। बहु उत्तमम्। अहं रचयित्री अस्मि। अहं ब्रह्मास्मि। समीचीनं। भवन्तः अस्मि इत्यस्य विषये किञ्चित् ज्ञातवन्तः। इदानीं वयम् एकम् अभ्यासं कुर्मः। कृष्णफलके कतिचन शब्दाः सन्ति। तस्य उपयोगं कृत्वा भवन्तः वाक्यानि रचयन्ति। अहं वैद्यः अस्मि। रचयन्ति? रचयन्तु। वदन्तु। बहुत्तमम्। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। अहं वाक्यं वदामि, भवन्तः परिवर्तनं कृत्वा वदन्ति। यथा अहं यं पृच्छामि सः एव वदतु। अस्तु वा? भवान् शिक्षकः अस्ति। अहं शिक्षकः अस्मि। भवान् मूर्खः अस्ति। अहं मूर्खः नास्मि। भवान् चित्रकारः अस्ति। अहं चित्रकारः अस्मि। भवती दुष्टा अस्ति। अहं दुष्टा न अस्मि। बहु समीचीनम्। अब आप लोग समझ गए होंगे कि मैं हूं इस अर्थ में अस्मि क्रियापद का उपयोग किया जाता है, जैसे अहम अरुणा अस्मि। अहं नायकः अस्मि। वयं नायकाः स्मः। अहं देशभक्तः अस्मि। वयं देशभक्ताः स्मः। अस्मि एकवचने, स्मः बहुवचने। इदानीं वयम् एकम् अभ्यासं कुर्मः वा? अहं भारतीयः अस्मि। वयं भारतीयाः स्मः। अहं सज्जनः अस्मि। अहं सन्तुष्टः अस्मि। अहं गायकः अस्मि। अहं वैद्यः अस्मि। बहु उत्तमम्। अस्मि का बहुवचन है स्मः, जिसका अर्थ है हम हैं। अब हम एक दृश्य देखेंगे जिसमें अस्मि और स्मः इन क्रियापदों का उपयोग किया गया है। हरि ओम्। हरिः ओम्। श्रीधरः खलु? आम्। अहं ललितकुमारः वदामि। अहो, ललितकुमारः कुतः वदति? अहं भोपालतः वदामि। भवान् इदानीं कुत्र अस्ति? अहं बेङ्गलूरुनगरे एव अस्मि। बेङ्गलूरुनगरे कुत्र अस्ति? गिरिनगरे एव अस्मि। तन्नाम गृहे एव अस्ति।
गृहतः प्रस्थितवान् मार्गे अस्मि। एवं भवन्तः सर्वे कथं सन्ति? वयं सर्वे कुशलिनः। भवन्तः? वयं सर्वे कुशलिनः स्मः। एवं कः विशेषः? विशेषः कोऽपि नास्ति, कुशलवार्तां ज्ञातुमेव दूरभाषां कृतवान्। एवं धन्यवादः। नमो नमः। चाकलेहः चाकलेहम् इच्छन्ति? अत्र का इच्छति? यदि चाकलेहम् इच्छति तर्हि अत्र आगच्छतु। यदि अहं तत्र आगच्छामि भवान् ददाति वा? आम्, अवश्यं ददामि। धन्यवादः। स्वागतम्। फलम् इच्छन्ति? कः फलम् इच्छति? अहम् इच्छामि। यदि फलम् इच्छति तर्हि अत्र आगच्छतु। यदि अहम् अत्रैव भवामि तर्हि तत्फलं न ददाति वा? न ददामि। यदि फलम् आवश्यकं तर्हि अत्र आगच्छतु। स्वीकरोतु। धन्यवादः। स्वागतम्। पिपासा अस्ति वा? पिपासा नास्ति? कस्य पिपासा अस्ति? भवतः पिपासा अस्ति? यदि पिपासा अस्ति तर्हि जलं पिबतु। आगच्छतु। स्वीकरोतु। स्वागतम्। यदि व्याघ्रः आगच्छति तर्हि भवान् किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं व्याघ्रं ताडयामि। बहु समीचीनं। भवान् किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं तत्रैव उपविशामि। भवान् किं करोति? यदि व्याघ्रः आगच्छति तदा अहं धावामि। यदि व्याघ्रः आगच्छति तर्हि अहं धावामि। उत्तमं। भवान् किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं तत्र शवासनं करोमि। भवती किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं गीतं गायामि। भवती किं करोति? यदि व्याघ्रः आगच्छति तर्हि अहं सुभाषितं श्रावयामि। बहु समीचीनम्। अहं यदि विदेशं गच्छामि तर्हि धनं सम्पादयामि। भवान् किं करोति? अहं प्रसिद्धक्षेत्रं पश्यामि। अन्यः कः वदति? यदि अहं विदेशं गच्छामि तर्हि अहं संस्कृतः प्रचारं करोमि। बहु उत्तमम्। यदि अहं विदेशं गच्छामि तर्हि अहम् अटामि। बहु समीचीनम्। यदि अहं विदेशं गच्छामि तर्हि किमपि ग्रामं पश्यामि। समीचीनम्। यदि अहं विदेशं गच्छामि तर्हि अहम् उन्नत अध्ययनं करोमि। समीचीनम्। यदि अहं विदेशं गच्छामि तर्हि अहं तत्र जनानां संस्कृतं पाठयामि। यदि गृहे माता तर्जयति तर्हि भवन्तः किं कुर्वन्ति? यदि माता तर्जयति तर्हि अहं पितरम् आश्रयामि। समीचीनम्। अहं वाक्यद्वयं वदामि। भवन्तः यदि तर्हि योजयन्ति। उदाहरणार्थम् अहं वदामि, धनम् अस्ति ददातु। यदि धनम् अस्ति तर्हि ददातु। दूरदर्शनम् अस्ति प्रवर्तयतु। यदि दूरदर्शनम् अस्ति तर्हि प्रवर्तयतु। अहं वाक्यानि वदामि, भवन्तः परिवर्तनं कुर्वन्ति? वृष्टिः भवति, सस्यानि आरोपयतु। यदि वृष्टिः भवति तर्हि सस्यानि आरोपयतु। परीक्षा आगच्छति, सम्यक् पठति। यदि परीक्षा आगच्छति तर्हि सम्यक् पठति। जलम् अस्ति, स्नानं करोति। यदि जलम् अस्ति तर्हि स्नानं करोति।
प्रवासं करोमि ज्ञानं संपादयामि। यदि प्रवासं करोमि तर्हि ज्ञानं सम्पादयामि। शान्तिम् इच्छामि भगवद्गीतां पठामि। यदि शान्तिम् इच्छामि तर्हि भगवद्गीतां पठामि। ज्ञानम् इच्छते वेदं पठतु। यदि ज्ञानम् इच्छति तर्हि वेदं पठतु। देशसेवां करोति सन्तोषः भवति। यदि देशसेवां करोति तर्हि सन्तोषः भवति। उत्तमा लेखनी अस्ति मम कृते ददातु। यदि उत्तमा लेखनी अस्ति तर्हि मम कृते ददातु। संस्कृतं पठति आनन्दः भवति। यदि संस्कृतं पठति तर्हि आनन्दः भवति। उत्तमम्। यदि तो इस अर्थ में यदि तरही इन अव्ययों का उपयोग किया जाता है। इसके बारे में पर्याप्त अभ्यास भी आपने देखा। वयम् इदानीम् एकं सुभाषितं शृणुमः। अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः योजकस्तत्र दुर्लभः। अमन्त्रमक्षरं नास्ति नास्ति मूलमनौषधम् अयोग्यः पुरुषो नास्ति योजकस्तत्र दुर्लभः। वयम् इदानीम् एकं सुभाषितं श्रुतवन्तः। तस्य अर्थः एवमस्ति। वर्णमालायां बहूनि अक्षराणि सन्ति। तादृशम् एकम् अपि अक्षरं नास्ति मन्त्राय उपयोगः न भवति इति। एवमेव प्रपञ्चे बहु मूलानि सन्ति। तादृशम् एकमपि मूलं नास्ति औषधाय योग्यं न इति। एवमेव प्रपञ्चे बहुजनाः सन्ति। ते सर्वे अयोग्याः न। यदि कश्चन योजकः मिलति तर्हि ते सर्वे योग्याः भवितुम् अर्हन्ति। इस सुभाषित का अर्थ है मंत्र बनने के लिए अयोग्य अक्षर कोई भी नहीं है। कोई भी जड़ी बूटी ऐसी नहीं है जिसे कोई औषध न बन सके और दुनिया में सर्वथा अयोग्य व्यक्ति कोई भी नहीं है। लेकिन इन तीनों का भी अच्छी तरह से जोड़ने वाला चाहिए जो दुर्लभ है। अहम् इदानीम् एकां कथां वदामि। सर्वे सावधानेन शृण्वन्तु। एकम् अरण्यम् अस्ति। अरण्ये एकः सन्यासी अस्ति। सः प्रतिदिनं भिक्षायाचनं कृत्वा जीवनं करोति। तस्य हस्ते एकं सुवर्णकङ्कणम् अस्ति। सः चिन्तयति सुवर्णकङ्कणस्य दानं करोमि इति। सः एकस्मिन् दिने जनान् आह्वयति, घोषणां करोति।
बहवः जनाः सम्मिलिताः भवन्ति। तदा सन्यासी घोषयति, अहम् अत्यन्तं निर्धनाय सुवर्णकङ्कणं ददामि। अत्र कः निर्धनः अस्ति इति। तदा बहवः जनाः अहं निर्धनः इति सन्यासी समीपम् आगच्छन्ति। परन्तु सन्यासी कस्मै अपि सुवर्णकङ्कणं न ददाति। एकस्मिन् दिने तस्य देशस्य महाराजः तेन मार्गेण आगच्छति। सः सन्यासी वचनं शृणोति। सः सन्यासी आश्रमं गच्छति। सन्यासी महाराजं समीपम् आह्वयति। सुवर्णकङ्कणं महाराजाय ददाति। सः सन्यासिनं पृच्छति, किं भो, अहं महाराजा अस्मि, मम समीपे प्रभूतम् ऐश्वर्यम् अस्ति, बहु धनम् अस्ति, परन्तु भवान् मम कृते किमर्थं सुवर्णकङ्कणं ददाति इति। तदा सन्यासी वदति, यस्य आशा अधिकम् अस्ति तस्मै एव अहं सुवर्णकङ्कणं ददामि। यद्यपि भवान् महाराजः अस्ति, तथापि भवतः आशा अधिका अस्ति, भवतः इच्छा अस्ति अहम् अन्यस्य राज्यस्य उपरि आक्रमणं करोमि, जयं सम्पादयामि, इतोपि अधिकम् ऐश्वर्यं सम्पादयामि इति। अतः भवान् निर्धनः एव। अतः अहम् एतद् सुवर्णकङ्कणं भवते दातुम् इच्छामि। सन्यासिनः वचनं श्रुत्वा महाराजस्य ज्ञानोदयः भवति। सः लज्जया स्वराज्यं प्रति गमिष्यति। कथायाः अर्थः ज्ञातः किल? धन्यवादः। नमो नमः।